ॐ नमो भगवते वासुदेवाय। अथ 90तमोऽध्यायः। श्रीशुक उवाच। सुखं स्वपुर्यां निवसन् द्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवैः स्त्रीभिश्चोत्तमवेषाभिर्नवयौवनकान्तिभिः कन्दुकादिभिर्हर्मेषु क्रीडन्तीभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मदच्युतभिर्मतङ्गजैः स्वलङ्कृतैर्भटैरश्वै रथैश्च कनकोज्ज्वलैः उद्यानोपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैर्नादितायां समन्ततः रेमे 16 पत्नीनामेकवल्लभः तावद्विचित्ररूपोऽसौ तद्गृहेषु महर्धिषु प्रोत्फुल्लोत्पलकल्लारकुमुदाम्भोजरेणुभिः वासितामलतो येषु कूजद्विजकुलेषु च विजहारविगाह्याम्भो ह्रदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च योषिताम् उपगीयमानो गन्धर्वैर्मृदङ्गपणवानकान् वादयद्भिर्मुदा वीणां सूतमागधबन्दिभिः सिच्यमानोच्युतस्ताभिर्हसन्तीभिः स्मरेचकैः प्रतिसिञ्चन् विचिक्रीडे यक्षिभिर्यक्षराडिव ताः क्लिन्नवस्त्रविवृतोरुकुचप्रदेशाः सिञ्चन्त्य उद्धृतबृहत्कबरप्रसूनाः कान्तं स्मरेचकजिहीरसयोपगुह्य जातस्मरोत्सवलसद्वदना विरेजुः कृष्णस्तु तत्स्तनविसज्जितकुङ्कुमस्रक् क्रीडाभिसङ्गधुतकुन्तलबृन्दबन्धः सिञ्चन्मुहुर्युवतिभिः प्रतिषिच्यमानो रेमे करेणुभिरिवेभपतिः परीतः नटानां नर्तकीनां च गीतवाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदात्तस्य च स्त्रियः कृष्णस्यैवं विहरतो गत्यालापेक्षितस्मितैः नर्मक्ष्वेलिपरिष्वङ्गैः स्त्रीणां किल हृताधियः ऊचुरुमुकुन्दैकधियो गिर उन्मत्तवज्जडं चिन्तयन्त्यो रविन्दाक्षं तानि मे गदतः शृणु महिष्य ऊचुः कुररिविलपसि त्वं वीतनिद्रानशेषे स्वपिति जगति रात्र्यामीश्वरो गुप्तबोधः वयमिव सखि कच्चिद्गाढनिर्भिन्नचेता नलिननयनहासोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुस्त्वं रोरवीषि करुणं बत चक्रवाकी दास्यं गता वयमिवाच्युतपादजुष्टां किं वा स्रजं स्पृहयसे कवरेण वोढुम् भो भोः सदा निष्टनसे उदन्वन् न लब्धनिद्रोऽधिगतप्रजागरः किं वा मुकुन्दापहृतात्मलाञ्छनः प्राप्तां दशां त्वं च गतो दुरत्ययां त्वं यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीधितिभिः क्षिणोषि कच्चिन्मुकुन्दगदितानि यथा वयं त्वं विस्मृत्य भोः स्थगितगीरुपलक्ष्यसे नः किं त्वाचरितमस्माभिर्मलया निलते प्रियं गोविन्दापाङ्गनिर्भिन्ने हृदि रयसि नः स्मरं
मेघः श्रीमन्स्त्वमसि दयितो यादवेन्द्रस्य नूनं श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः अत्युत्कण्ठः सबलहृदयोऽस्मद्विधो बाष्पधाराः स्मृत्वा स्मृत्वा विसृजसि मुहुर्दुःखदस्तत्प्रसङ्गः प्रियरावपदानि भाषसे मृतसञ्जीविकया नया गिरा करवाणि किमद्य ते प्रियं वद मे वल्गितकण्ठकोकिल न चलसि न वदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अपि बत वसुदेवनन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विधर्तुं शुष्यध्रदाः करशिता बत सिन्धुपत्न्यः सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः यद्वद् वयं मधुपते प्रणयावलोकमप्राप्य मुष्टहृदयाः पुरुकरसिताः स्म हंसस्वागतमास्यतां पिब पयो ब्रूह्यङ्गसौरेः कथां दूतं त्वां नु विदाम कच्चिदजितः स्वस्त्यास्त उक्तं पुरा किं वा नश्चलसौहृदः स्मरति तं कस्माद् भजामो वयं क्षौद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रियाम् इतीदृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिं श्रुतमात्रोऽपि यः स्त्रीणां प्रसह्याकर्षते मनः उरुगायोरुगीतो वा पश्यन्तीनां कुतः पुनः याः सम्पर्यचरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां किं वर्ण्यते तपः एवं वेदोदितं धर्ममनुतिष्ठन् सतां गतिः गृहं धर्मार्थकामानां मुहुश्चादर्शयत्पदम् आस्थितस्य परं धर्मं कृष्णस्य गृहमेधिनाम् आसन् 16,000 महिष्यश्च शताधिकम् तासां स्त्रीरत्नभूतानामष्टौ याः प्रागुदाहृताः रुक्मिणी प्रमुखा राजन्स्तत्पुत्राश्चानुपूर्वसः एकैकस्यां 10 कृष्णो जीजनदात्मजान् यावत्यात्मनो भार्या अमोघगतिरीश्वरः तेषामुद्दामवीर्याणामष्टादश महारथाः आसन्नुदारयशसस्तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुरेव च साम्बो मधुर्बृहद्भानुश्चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवः सुनन्दनः चित्रबाहुर्विरूपश्च कविर्न्यग्रोध एव च एतेषामपि राजेन्द्र तनुजानां मधुद्विषः प्रद्युम्न आसीत् प्रथमः पितृवद रुक्मिणीसुतः स रुक्मिणो दुहितरमुपयेमे महारथः तस्मात् सुतो निरुद्धो भून् नागायुतबलान्वितः स चापि रुक्मिणः पौत्रीं दौहित्रो जगृहे ततः वज्रस्तस्याभवद्यस्तु मौसलादवशेषितः प्रतिबाहुरभूत्तस्मात् सुबाहुस्तस्य चात्मजः सुबाहोः शान्तसेनोऽभूत् क्षतसेनस्तु तत्सुतः न ह्येतस्मिन् कुले जाता अधना अबहुप्रजाः अल्पायुषोऽल्पवीर्याश्च अब्रह्मण्याश्च जज्ञिरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुमपि वर्षायुतैर्नृप 3 कोट्यः सहस्राणामष्टाशीतिशतानि च
आसन् यदुकुलाचार्याः कुमाराणामिति श्रुतं। सङ्ख्यानं यादवानां कः करिष्यति महात्मनां। यत्रायुतानामयुत लक्षेणास्ते स आहुकः। देवासुराः वहता दैतेया ये सुदारुणाः। ते चोत्पन्ना मनुष्येषु प्रजादृप्ता बबाधिरे। तन्निग्रहाय हरिणा प्रोक्ता देवा यदोः-कुले। अवतीर्णाः कुलशतं तेषामेकाधिकं नृप। तेषां प्रमाणं भगवान् प्रभुत्वेनाभवद्धरिः। ये चानुवर्तिनस्तस्य बभृधुः सर्वयादवाः। शय्यासनाटनालाप क्रीडास्नानादिकर्मसु न विदुः सन्तमात्मानं वृष्णयः कृष्णचेतसः। तीर्थं चक्रे नृपोनं यदजनियदुषु स्वः सरित्पादशौचं। विद्विट्स्निग्धाः स्वरूपं ययुरजितपरा श्रीर्यदर्थेऽन्ययत्नः। यन्नामामङ्गलघनं श्रुतमथ गदितं यत्कृतो गोत्रधर्मः। कृष्णस्यैतन्न चित्रं क्षितिभरहरणं कालचक्रायुधस्य। जयति जननिवासो देवकी जन्मवादो। यदुवरपर्षत्स्वैर्दोर्भिरस्यन्न धर्मं। स्थिरचरवृजिनघनः सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामदेवम्। इत्थं परस्य निजव्रत्मरिरक्षयात् लीलातनोस्तदनुरूपविडम्बनानि। कर्माणि कर्मकषणानि यदुत्तमस्य श्रूयादमुष्यपदयोरनुवृत्तिमिच्छन्। मर्त्यस्तयानुशवमेधितया मुकुन्द श्रीमत्कथाश्रवणकीर्तनचिन्तयैति। तद्धाम दुस्तरकृतान्तजवापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्थाः। श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्र्यां पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम 90तमोऽध्यायः।